नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतव्योमसेनायाः शक्तिं वर्धावयितुं 14,100 रफाल् युद्धविमानानां क्रये भारतराष्ट्रेण पद्धतिम् आविष्क्रियते। जून् मासस्य मध्यकाले फ्रान्स् राष्ट्रे 7 राष्ट्राणाम् उच्चकोटिसमाहारे अस्मिन् विषये बृहती चर्चा समभवेत्। भारतराष्ट्रस्य ऐतिहासिके अस्मिन् युद्धसमये माक्किं 3.25 लक्षं कोटिरूप्यकाणां व्यवहारः एव सम्भविष्यति। अतः भारतव्योमसेनायाः सकाशे 500,100 राफेल् युद्धविमानानां बृहत् शेखराणि भविष्यन्ति। ऑपरेशन सिंधूर समये एतेषां राफेल् विमानानां योगदानं प्रशंसावहं च आसीत्। गायकं रापर् वेडं विरुद्ध्य शार्दूलदण्डव्यवहारे वनपालसङ्घेन कृते व्यवहारे अस्य अहिताय एव वर्तते इति कथ्यते। अस्य कण्ठे धृतं शार्दूलदण्डं यथार्थं भवतीति कल्कट्टा सुवोळजी प्रयोगशालायाः सूचनां दत्तम् अस्ति। नियमविरुद्धेन शार्दूलदण्डं स्ववशं कृतम् इति एव व्यवहारः अत्र तिष्ठति। 3 वर्षाणि यावत् दण्डशिक्षायां पर्याप्तायाम् अस्यां व्यवहारे झटित्येव वेडं विरुद्ध्य वनपालसङ्घः कर्शननिर्णयः स्वीकरिष्यति। अतीतवर्षे एप्रिल् मासे वेडम् अभिभाव्य 6 सुहृदः कञ्जाव् इति उन्मादकवस्तुसहितं रक्षिपुरुषैः निगृहीतम् आसीत्। अस्मिन् समये च हाररूपेण धृतं शार्दूलदण्डं वनपालसङ्घाः अस्मात् निगृहीतवन्तः आसन्। धन्यवादः।